अत्र स्नातकोत्तर पाठशालायां भवतां समेषां स्वागतम् अत्र विधीयते। अयि भो मित्राणि छात्रश्च भवतां समक्षं तावत् सूर्यसिद्धान्तग्रन्थम् अवलम्ब्य यः खलु पाठः निर्धारितः वर्तते, कालविचारः, कालज्ञानं वा कालस्य औचित्यं वा तद् सम्यक्तया उपस्थापयामि। वस्तुतः विश्वस्य उत्पत्ति स्थिति लय प्रभृतयः सर्वेपि विषयाः काले एव सन्निहिताः सन्ति, काले एव गतिमान् वर्तन्ते, गतिमन्तः सन्ति च। अतः कालं विहाय कोऽपि प्राणी जगति स्थातुं न शक्नोति। कालस्य महिमा अस्माकं वेदादारभ्य पौरुषेयग्रन्थेषु अपौरुषेयग्रन्थेष्वपि समुचितम् उल्लिखितं वर्तते। वेदास्तावत् यज्ञकर्म प्रवृत्ताः, कालानुपूर्वाः विहिताश्च यज्ञाः। एवं च यः ज्योतिषं वेद स वेद यज्ञान्। अनेन प्रकारेण ज्योतिषशास्त्रं कालविधानशास्त्रं वर्तते। कालस्य केन प्रकारेण प्रयोगः अस्माभिः कर्तुं शक्यते, कालस्य कलना कथं कर्तुं शक्यते, कालस्य यद् विवरणं यच्च स्वरूपम् अस्माकं शास्त्रे प्रतिपादितं वर्तते तद् ज्ञानं कथं कर्तुं शक्यते इत्यत्र अस्माभिः उपस्थाप्यते। कालं विहाय कोऽपि प्राणी किमपि कर्तुं समर्थो न भवितुं शक्नोति। वस्तुतः काल एव कारणं वर्तते जगत् उत्पत्ति विषये। अतः जगद् उत्पत्तौ यः ये केऽपि हेतवः सन्ति तत्र कालस्य मुख्यरूपेण प्रतिपादनम् अस्माकं शास्त्रेषु प्राप्यते। यः कालः वर्तते, यस्य चर्चा भवतां समक्षं मया क्रियते, वस्तुतः स विषयः ज्योतिषशास्त्रस्य वर्तते। ज्योतिषशास्त्रं कालविधानशास्त्रं वर्तते। कालस्य सुयोगत्वात् या कापि स्थितिः भवति, यत् किमपि स्वरूपं च अस्माकं समक्षं समुपयाति, तत् सर्वमपि ज्योतिषशास्त्रेण स्पष्टतया परिगणितुं शक्यते। अतस्मादेव कारणात् अस्माकं सिद्धान्तग्रन्थेषु प्राथम्येन कालस्य निरूपणम् आचार्यैः कृतमिति। यदि अत्र भवतां समक्षं सूर्यसिद्धान्तग्रन्थम् अवलम्ब्य कालस्य चर्चा मया क्रियते, तर्हि कालस्य प्रयोजनं प्रामुख्येन अस्माकं पुरतः उपस्थितो भवति। कथं कालस्य अध्ययनम् अस्माभिः कर्तव्यं, कथं कालगणना वा कर्तव्या, कथं कालस्य औचित्यं वा अस्माभिः अधीतव्यम्। एवं अनेन पाठेन अर्थात् यः छात्रः, ये केऽपि छात्राश्च अयं तावत् पाठं पठिष्यति, तर्हि स कालज्ञाने निपुणः भविष्यति। एवमेव वेदज्ञाने कालस्य कीदृशं स्वरूपं भवति, एतस्मिन् कर्मणि दक्षाः भविष्यन्ति। एवमेव प्राचीनशास्त्रे कालस्य यत् स्वरूपम् अस्माकं शास्त्रे समुपस्थितो भवति, तस्य ज्ञाने स बालकः छात्रश्च निपुणः भविष्यति। अनेन क्रमेण कालस्य औचित्यं भवतां समक्षम् उपस्थितो भवति। तावत् न केवलं कालस्य कलना अस्माकं ज्योतिषशास्त्रे एव कृतं वर्तते, अपि च बहुष्वपि शास्त्रेषु कालस्य प्रतिपादनं सम्यक्तया आचार्यैः कृतमिति। पश्यन्तु, तावत् वेदेषु पूर्णो ब्रह्माण्डोऽयं कालः अथर्ववेदे प्राप्यते, ऋग्वेदे च कालस्य महिमा प्रतिपादितं वर्तते। पुराणेषु यदि भवद्भिः दृश्यते, पुराणेषु अतीव सूक्ष्मरीत्या कालस्य महिमा प्रतिपादिता वर्तते। कालस्य औचित्यं, कालकलनायाः यानि साधनानि, कालकलनायाः तावत् यद् वैशिष्ट्यम् अस्माकं संस्कृतवाङ्मये येन प्रकारेण प्रतिपादितं वर्तते, तत् सर्वमपि वस्तुतः प्रशंसनीयं वर्तते। येन प्रकारेण सूक्ष्मरीत्या कालस्य गति स्थिति लयादि प्रभृति विषयाणां चर्चा
ज्योतिषशास्त्रे प्रतिपादितं वर्तते तथा अन्यत्र नास्ति। कथम इति युक्त्या यतो हि जे केपि अस्माकं जे केचन आचार्याः सन्ति ते सर्वेपि कालम् अधिकृत्य तावत् विषयस्य उपस्थापनं कुर्वन्ति। अस्माकं जे भास्कर प्रभृतयः आचार्याः सन्ति तें कालतन्त्र जगुः इति परिभाषया कालस्य औचित्यं सर्वप्रामुख्येन तावत् अस्माकं पुरतः उपस्थापयति। एवञ्च कालस्य कालविधानत्वं कथं, यतो हि पूर्वमेव मया उक्तं यथा वेदांग ज्योतिषे प्रतिपादितं वर्तते तम अनुसृत्य तया एव रीत्या भास्कराचार्येण अपि वेदा हि यज्ञार्थम् अभिप्रयुक्तः कालानुपूर्वा विहितास्य यज्ञा इत्यादयः श्लोकाः तत्र तेन उद्घोषिताः लिखिताश्च। तत् वेदस्य यद्मूलं वर्तते तत्तु वेदास्तावत् यज्ञकर्म प्रवृत्ता। यज्ञकर्मणः विधानं केन प्रकारेण कर्तव्यं, कथं यज्ञादीनां सम्पादनं भवेत्, कदा च हवनं भवेत्, कदा च एतस्य आयोजनं भवेत्, कदा च एतस्य सम्पूर्तिः भवेत्, एतत् सर्वमपि कालाधीनं भवति। स कालः कीदृशः वर्तते, तस्य स्वरूपं च कदा वर्तते, केन प्रकारेण तस्य औचित्यं ज्ञानं कर्तुं शक्यते, अथवा सूक्ष्मरीत्या अथवा स्थूलरीत्या वा कः कः कालः भवति, कियन्तः तावत् तेषां भेदाः सन्ति, उपभेदाश्च वर्तन्ते, एतत् सर्वम् अपि अत्र सारल्येन प्राप्यते। मन्ये तावत् कालस्तु विशेषरूपेण ज्योतिषशास्त्रस्यैव विषयः, परन्तु वाक्पदीये अपि कालस्य महत्त्वम् आचार्य भर्तृहरिणा समुद्घोषितम्। कालम् एव विदो विदुः। एवञ्च न केवलं ज्योतिषे अपि व्याकरणशास्त्रे, साहित्यशास्त्रे, दर्शनशास्त्रे, वेदांगे, वेदे, कर्मकांड प्रभृति ग्रंथेषु मुख्यरूपेण कालस्य महिमा प्रतिपादिता वर्तते। यथा भवद्भिः एव किमपि कर्म तावत् क्रियते, सम्पाद्यते च, तर्हि कालस्य अपेक्षा क्रियते। मया इदं कर्म कदा कर्तव्यं भवति, कदा करणीयं भवति। एवञ्च कालस्य स्वरूपं विभाजनं, कालस्य शुभाशुभत्वं च ज्योतिषशास्त्रे निर्दिष्टं वर्तते। अतः सर्वप्रथमं कालस्य यद् वैशिष्ट्यं वर्तते तदेव ग्रन्थकारेण तावत् अस्माकं पुरतः उपस्थापयति। एवं यदि अस्माभिः दृश्यते सूर्यसिद्धान्तग्रन्थेऽस्मिन् यत् कीदृशं स्वरूपं वर्तते अस्य कालस्य, तर्हि प्राप्यते लोकानाम् अन्तकृतकालः कालोऽन्यः कलनात्मकः। अयं तावत् श्लोकस्य आद्यं पद्यं वर्तते। लोकानाम् अन्तकृतकालः कालोऽन्यः कलनात्मकः। कालः द्विविधः तत्र प्रतिपादितं वर्तते। कथं लोकानाम् अन्तकृतकालः, एकः यः कालः भवति स तु अन्तकृतः विनाशकर्ता च भवति। यथा अस्माकं समाजे तस्य प्रयोगः सम्यक्तया क्रियते, स तु कालेन कबलीकृतः, स कालेन ताडितः, कालेन दण्डितः, कालेन भोक्तः, एवं प्रयोगः अस्माभिः कर्तुं शक्यते, क्रियते च। एवं यः कालः भवति अन्तकृतः, यथा प्रलयः भवति, प्रलयसदृशः या कापि घटना अस्माकं पुरतः उपस्थिता भवति, तासां समेषाम् अपि गणना कालमाध्यमेनैव अस्माभिः कर्तुं शक्यते। एवं यः प्रथमः कालः भवति स तु अन्तकृतकालः भवति। लोकानाम् अन्तकृतकालः कालो अन्यः कलनात्मकः। अन्यः यः द्वितीयः कालः भवति स तु कलनात्मको भवति। अत्रैव वैशिष्ट्यम् अस्माभिः दृश्यते। कलसंख्याने धातुत्वात् गणनार्थे कालशब्दस्य यद् प्रयोगम् अस्माकं समक्षम् उपयाति तस्य वैशिष्ट्यम् अत्रैव दृश्यते। किं लोकानाम् अन्तकृतकालः प्रथमः कालः स तु गतः, तस्य व्यवहारः प्रायः जगति क्रियते, समाजे च क्रियते, प्रायः सा सर्वेपि जानन्ति। न केवलं संस्कृतगिराय वा एतस्य प्रयोगः कर्तुं शक्यते, अपि तु सर्वासु भाषासु एतस्य प्रयोगः अस्माभिः क्रियते, प्रयोगं च विधास्यते तावत्। एवं यः अन्यः कलनात्मकः कालः भवति तस्य
ज्ञानम अस्माभिः कर्तुं शक्यते। तज्ज्ञानम आधारीकृत्य एव ज्योतिष शास्त्रे सर्वं प्रतिष्ठितं वर्तते, सर्वम् अपि वर्णितं वर्तते। यः कलनात्मकः कालः भवति तस्मिन् विषये आचार्येण उच्यते तावत् सस्थूल सूक्ष्मत्वान् मूर्तश्चामूर्तम् उच्यते। सस्थूल सूक्ष्मत्वान् अर्थात कलात्मक कालस्य भेदद्वयं तत्र प्राप्यते। यः खलु आद्यः भेदः वर्तते स वर्तते स्थूल कालः, यः द्वितीयः भेदः वर्तते कलनात्मक कालस्य स वर्तते सूक्ष्म कालः। स्थूल कालः अर्थात यस्य व्यवहारः अस्माभिः क्रियते, यश्च स्वरूपम् अस्माभिः पुरतः दृश्यते तावत्। इदानीं कति वादनं भवति, भवद्भिः कदा गन्तव्यं, कदा आगमनं भवति, इदं कार्यं कदा कस्मिन् पर्वणि कर्तुं शक्यते, कस्मिन् पर्वणि किं कर्तव्यम्, इतो पूर्वं किं जातम्, इतो पश्चात् किं भविष्यति, एतत् सर्वम् अपि स्थूलकालेन अस्माभिः व्यवहारः क्रियते। यथा भवताम् आयुः कियत् परिमितं भवति, आयुः ज्ञानं वर्षाधारेण कर्तुं शक्यते। तावत् कति वर्ष परिमितं, 70 वर्ष परिमितं, 80 वर्ष परिमितं, शतायुः वा, एतस्य ज्ञानम् अस्माभिः स्थूलकालेनैव ज्ञातुं शक्यते। स्थूल न स्थूल पदस्य यदि अर्थः अस्माभिः गृह्यते तर्हि मूर्तरूपेण शास्त्रकारेण उक्तम् अस्ति। सस्थूल सूक्ष्मत्वान् मूर्तश्चामूर्तम् उच्यते। मूर्तपदेन अर्थात् स्थूलकालेनैव इदं सर्वम् अपि जगति यत् कर्म अस्माभिः आचर्यते, व्यवहारश्च क्रियते, तत्सर्वम् अपि स्थूलकालेनैव निगदितुं शक्यते। यः खलु अन्यः कालः वर्तते स वर्तते सूक्ष्मकालः। सूक्ष्मधिया अर्थात यस्य गणना अस्माभिः न कर्तुं शक्यते। यदि अस्माभिः कालस्य औचित्यं, कालस्य प्रवृत्ति वा अस्माभिः ज्ञायते चेत् कीदृशं स्वरूपम् अस्माकं शास्त्रे प्रतिपादितं वर्तते। कदा कालस्य प्रवृत्तिः सञ्जाता, कथं च कालस्य ज्ञानं कस्मिन् स्थानविशेषे सर्वप्राथम्येन कृतम्, अर्थात् कालस्य प्रवृत्तिः मुख्यतया सूर्येणैव प्रतिपादितं वर्तते। काल एव हि विश्वात्मा व्यापार इति उच्यते। विश्वस्य आत्मा वर्तते अयं कालः। कालम् अधिकृत्य तावत् सर्वम् अपि प्रचलति जगति विश्वेस्मिन्। अतः काल प्रवृत्ति विषये आचार्येण उक्तं लंका न गर्जयाम उदयाच्च भानुः। अनेन प्रकारेण भास्कराचार्येण प्रतिपादितं स्वकीय शास्त्रे। एवं च सूर्य सिद्धान्ते लंकायाम् अर्धरात्रिकः इति पदेन कालस्य प्रवृत्तिः सर्वप्रथमं लंकायाम् एव जातं। ततः एव कालस्य गणना, कालस्य कलना अस्माकं शास्त्रे सञ्जाता। यः खलु लंका वर्तते स संज्ञा वर्तते, तस्य प्रयोगः अस्माकं शास्त्रे निरक्षदेशमाध्यमेन कृतं वर्तते। अर्थात् यत्र क्षांशः शून्यपरिमितं भवति तदेव लंका इति। चतस्रिषु नगरेषु यद्वैशिष्ट्यं वर्तते तत् ग्रन्थकारेण स्वस्वशास्त्रे प्रतिपादितं वर्तते। सर्वमपि प्रतिपादितं। यतोहि लंकायां कीदृशी स्थितिः भवितुं शक्नोति, रोमके, सिद्धपुरौ एवमेव जमकोटौ च कीदृशं स्वरूपं भवति, कीदृशं स्वरूपं कालस्य अस्माकं समक्षम् उपस्थितो भवति, एतत् सर्वमपि तत्र निबद्धं वर्तते। इदानीं कालस्य यत् स्वरूपं भवतां समक्षं मया उपस्थापितं स तु आलेखमाध्यमेन अपि दृश्यते। कालस्य तावत् प्रमुखरूपेण भेदद्वयं प्राप्यते। एकः अन्तःकृतकालः, अपरः यः कालस्तु कलनात्मकः कालः भवति। एवं च कलनात्मक कालस्य भेदद्वयं स्थूल सूक्ष्मत्वात्, अर्थात् एकः कालः स्थूलकालः, अपरश्च यः कालः भवति स तु सूक्ष्मकालः भवति। सूक्ष्मकालस्य प्रयोगः अस्माभिः न कर्तुं शक्यते। केनचित् मन्ये तावत् आचार्येण उक्तम् अस्ति यत् अंकसापेक्ष यत् ज्ञानम् अस्माभिः क्रियते तत्तु मूर्तस्वरूपम् अर्थात् स्थूलकालः भवति। एवं च वर्णसापेक्षमाध्यमेन यः विचारः अस्माभिः क्रियते, या च गणना अस्माभिः क्रियते स तु सूक्ष्मकालस्य प्रतिनिधिभूतो इयं भागः भवति। अनेन प्रकारेण कालस्य औचित्य विषये बहवः सिद्धान्तः, तत्र बहवः भेदाश्च प्राप्यन्ते। भवतां समक्षम् इदानीं यत् स्वरूपं वर्तते अस्माकं शास्त्रे
कालम अधिकृत्य सूर्य सिद्धांते ग्रंथेस्मिन् यद् लिखितं वर्तते तत् सम्यक्तया सारल्येन च उपस्थापयामः। तत्र उक्तम् आचार्येण प्राणादिः कथितो मूर्तस्त्रुट्यादो अमूर्त संज्ञकः षड्भिः प्राणैर्विनाडी स्यात् तत्षष्ट्या नाडिका स्मृता नाडीषष्ट्या तु नक्षत्रम् अहोरात्रं प्रकृतितं तत्त्रिंशता भवेन्मासः सावनो अर्कोदयैस्तथा ऐन्दवस्तिथिभिस्तद्वत् संक्रांत्या सौर उच्यते। अनेन प्रकारेण भवन्तः पश्यन्तु तावत् प्राणादि कथितो तुर्टः मूर्तः तुर्ट्यादो अमूर्त संज्ञकः। प्राणादीनां यः प्रयोगः अस्माकं शास्त्रे कृतं वर्तते एवं च त्रुट्यादीनां त्रुटिपदेन कालस्य सर्वातिसूक्ष्मः यः विभागः वर्तते अर्थात् त्रुटितः न्यून कालस्य परिमापकम् अस्माकं शास्त्रे न प्रवर्तितं वर्तते न च प्रतिपादितं वर्तते। सर्वातिसूक्ष्मः यः काल विभागः वर्तते अतीव सूक्ष्मः स तु वर्तते त्रुटिः। अतस्मादेव कारणात् सिद्धान्तस्य परिभाषायां सिद्धांत स्कंधस्य परिभाषायाम् आचार्येण भास्करेण उक्तं यत्र त्रुट्यादि प्रलयांत काल कलना अर्थात त्रुटिः कथमिव गृहीता तत्र त्रुटेः यद्वैशिष्ट्यम् अस्माकं शास्त्रेषु प्रतिपादितं वर्तते तत्तु सर्वावयवोऽपि सूक्ष्मः। अतस्मादेव कारणात् त्रुट्यादि प्रलयांत काल करना त्रुटितः आरभ्य तावत् प्रलयपर्यन्तं कालस्य यत्र कलना क्रियते यत्र गणना क्रियते अर्थात् अनेन पद्येनापि यत् उत्पद्यते यत् अस्माकं समक्षम् उपस्थितं भवति तावत् तत् किं भवति कालस्य महिमा एव अस्माकं शास्त्रे प्रतिपादितं वर्तते। परिभाषायाम् आदौ एव आचार्य भास्करेण एवं प्रतिपादितं वर्तते त्रुटितः आरभ्य कल्पपर्यन्तं कालस्य कलना यत्र प्रतिपादितं वर्तते। यदि कालतो अन्यद्यपि यदि वैशिष्ट्यम् अस्माकं शास्त्रस्य वर्तते यानि वैशिष्ट्यानि वा प्रतिपादितानि सन्ति तासु सर्वासु कालस्य महत्त्वम् अतीव गणनीयं वर्तते कनिष्ठिकाधिष्ठितं च वर्तते। अतस्मादेव कारणात् कालस्य महिमा आचार्येण सम्यक्तया तत्र प्रतिपादिता। अत्र पश्यन्तु तावत् प्राणादि कथितो मूर्तः त्रुट्यादो अमूर्त संज्ञकः। अमूर्त संज्ञकः यः विभागः स तु त्रुटिः भवति अजः प्राणादि भट्ट स तु मूर्ता भवति अर्थात् मूर्तामूर्त स्थूल सूक्ष्मयोर्मध्ये ये केऽपि विभागाः सन्ति ते सर्वेपि विभागाः अत्र अस्माकं पुरतः उपस्थिताः भवन्ति। यथा स्थूलमाने अस्माभिः किं कः व्यवहारः तावत् क्रियते कलायाः विकलायाः प्रतिविकलायाः अंशस्य एवं च रास्याः एवं भगणस्य एवमेव यः प्रयोगः अस्माभिः क्रियते। अन्यद् स्थिरं मानात्मकं नाडीवृत्तीयं यद् मानम् अस्माभिः गृह्यते तद् वर्तते फलं विफलं फलम् एवमेव घटी एवमेव दिनम् एवं च मासः वर्षम् अनेन प्रकारेण वर्षादीनां समूहाः कल्पप्रभृतयः शब्दाः युगप्रभृतयः शब्दाः इतो एव तावत् वर्तन्ते। यदि कालस्य कलना अस्माभिः क्रियते तर्हि इदं स्वरूपं स्थूलकालस्य भवत्येव। अन्यत् यद् वैशिष्ट्यम् अस्माकं शास्त्रे आगच्छति तत् नवविधकालमानानां चर्चा वर्तते। स्थूलमानेषु नवविधकालमानस्य अतीव महत्त्वपूर्णं स्थानं वर्तते। नवविधकालमानज्ञानं विना कदापि ज्योतिषशास्त्रस्य गणना अस्माभिः न कर्तुं शक्यते। ज्योतिषशास्त्रस्य या प्रक्रिया वर्तते सा तु नवविधकालमानेनैव प्रतिपादिता वर्तते। कथम् अस्माभिः चान्द्र इत्यस्य उच्चारणं क्रियते सौरस्य उच्चारणं क्रियते नक्षत्रम् इति अधिकृत किमपि उच्यते तावत् किं भवति तावत् कथम् एतस्य प्रयोगः आचार्यैः कृतमिति तावत् यथा ब्राह्ममानं देव्यमानं पैतृमानं प्रजापत्यमानं गौरवमानं सौरमानं सावनमानं चान्द्रमानं नक्षत्रमानं चेति एते नवविधकालमानानि सन्ति। स्थूलकालस्य यद् स्वरूपम् अस्माकं पुरतः उपस्थितो भवति
तस्य स्वरूपं नवविध कालमाने नैव अस्माभिः ज्ञातुं शक्यते। अतो सर्वप्राथम्यता न तावत् यद् ब्राह्ममानं वर्तते स तु ब्रह्मणा सम्बन्धितः वर्तते। ब्रह्मणः आयुषः कीदृशः वर्तते, कथम् एतस्य गणना वा अस्माभिः कर्तुं शक्यते, एतत् सर्वमपि ब्राह्ममाने प्रतिष्ठितं वर्तते। एवमेव दिव्यमानं देवीभवं दिव्यं देवानामिदं दिव्यम् इदमपि गणना अस्माभिः क्रियते। अर्थात देवानां सम्बन्धितं यद् किमपि वैशिष्ट्यं कालस्य वर्तते तत् सर्वमपि दिव्यमाने एव समाहृतं वर्तते। एवमेव पितृणा सम्बन्धितं यजमानं विधोर्धभागे पितरो वसन्तः स्वाधा सुधादिधितमा मनन्ति इत्यनेन विधोर्धभागे पितॄणां निवासः ज वर्तते यच्च स्वरूपं प्रतिपादितं वर्तते अस्माकं शास्त्रेषु तेषां गणना कथं कर्तुं शक्यते एतादृशी व्यवस्थाचार्येण तत्र पैत्रमानेन कृता मन्यतावत्। एवमेव प्रजापत्यमानम् अर्थात ये मनवः सन्ति ते प्रजापत्यंशेन समुद्भवाः सन्ति। अतस्मादेव कारणात् यद् प्राजापत्यमानं तदेव मनुमानम् आचार्येण स्वयम् उच्यते न तत्र द्युर्निसोर्भेदः अनेन सिद्धं भवति यत् प्रजापत्यमाने तादृशः रात्रि दिवसयोर्मध्ये न कोऽपि भेदः भवितुम् अर्हति। इदं मानं प्रजापत्यमानं भवति यस्य व्यवहारः जुगादिगणनायां कल्पादिगणनायां वा अस्माभिः कर्तुं शक्यते। एवमेव गौरवमानं भवति गुरोः इदम् अर्थात गुरोः सम्बन्धितं यजमानं वर्तते यच्च वैशिष्ट्यम् अस्माकं शास्त्रेषु प्रतिपादितं वर्तते। बृहस्पतिर्मध्यम राशि भोगात् सांवत्सरं सांहितिका वदन्ति। एवं च मध्यम मानेन गुरोर्गौरवत्सरः। एवमेव संवत्सर नाम पदस्य यः प्रयोगः अस्माभिः क्रियते षष्टि संवत्सराणां पंचांगादिषु लोकेषु संहितादिषु च यद् वैशिष्ट्यम् अस्माकं शास्त्रे प्रतिपादितं वर्तते तादृशानां समेषामपि विषयाणां संवत्सर प्रभृतयः विषयाणां ज्ञानं गौरवमानान्येनैव कर्तुं शक्यते। एवं यद् भवति सौरमानम् अर्थात् सूर्येण समुत्पन्नं मानं सौरमानं भवति। सूर्येण तु सावनमानस्य सम्पूर्तिः भवितुं शक्नोति भवत्येव, परञ्च उदयादुदयो भानुं सावनं तत्र प्रकीर्तितम्। अनेन रवेः एकांश यद् भोगकालः स तु सावनदिनं भवति, परञ्च तत्र उदयोर्मध्ये प्रवृत्तिः यदि संजायते चेत् सावनमानं भवति। अनयोर्मध्ये अयं खलु भेदः वर्तते। एवमेव चान्द्रमानम् अस्माकं शास्त्रेषु प्रतिपादितं वर्तते स्थूलकाले अर्थात् तिथ्यात्मकं यदमानं वर्तते स तु चान्द्रमानं वर्तते। वस्तुतः चान्द्रपदेन चन्द्रस्यैव ग्रहणम् अस्माभिः क्रियते कर्तुं शक्यते वा, शास्त्रेषु अपि अङ्गीकृतं वर्तते वर्णितं च वर्तते, परञ्च रविर्चन्द्रयोर्मध्ये यदन्तरं समुपयाति तत् तिथि इत्यादिना अस्माभिः व्यवहारः क्रियते। एवञ्च तिथ्यन्ते कलयाज अनेन अमरकोश कार्येण अनेन प्रकारेण अमरकोशेऽपि प्राप्यते यत् तिथिपदस्य को अभिप्रायः तत्र भवति। एवमेव न क्षरतीति नक्षत्रं यत्र गतेरभावः वर्तते तादृशानि सन्ति अस्माकं नक्षत्राणि। नक्षत्रम् अधिकृत्य छात्र नक्षत्र संबंधितं यद्वैशिष्ट्यं वर्तते यच्च कालस्य स्वरूपं वर्तते तत्सर्वमपि नक्षत्रमाने प्रवर्तितं वर्तते, नक्षत्रमानेषु निबद्धं वर्तते। अनेन प्रकारेण स्थूलकालस्य व्यवहारः जगति बहुधा भवति। अत्र पश्यन्तु तावत् कीदृशं स्वरूपं कालस्य अस्माकं शास्त्रे प्रतिपादितं वर्तते, कया रीत्या च एतस्य गणना अस्माभिः कर्तुं शक्यते। तावत् प्रमुखरूपेण किं भवति, स्थूल सूक्ष्मयोर्मध्ये यदन्तरं शास्त्रकारेण प्रतिपादितं वर्तते तत्तु मया भवतां समक्षं सारांशरूपेण उपस्थापितम्। इदानीं कालस्य यः अन्यः पक्षः वर्तते यश्च विचारणीयः, यथा ज्योतिषशास्त्रे कालस्य यत् स्वरूपम् अस्माकं समक्षम् उपस्थितो भवति तावत् तस्य विचारः क्रियते। बहवः एतादृशाः मासाः सन्ति येषां प्रयोगः अस्माभिः क्रियते कर्तुं शक्यते वा। यथा न केवलं मासपदेन एकस्यैव ग्रहणम् अस्माभिः क्रियते, न तु केवलं दीनपदेन एकस्यैव ग्रहणम् अस्माभिः क्रियते, चान्द्रदिनमपि क्रियते, सावनदिनमपि क्रियते। तत्र विभागः तादृशः एव वर्तते, न तु अन्यः विभागः वर्तते।
दिनस्य जद स्वरूपम दिनम दिनेशस्य जतत्र दर्शने भवति, परंतु चांद्रमाने तथा न भवति, दिनेशस्य दर्शनम न भवति, नक्षत्र दिनपदेन दिनेशस्य दर्शनम न भवति, तत्र किं कर्तुं शक्यते, तदा केन प्रकारेण तस्य संयोजनं वियोजनं वा अस्माभिः कर्तव्यम्, अयं खलु विचारणीयः। वस्तुतः चांद्रमाने चंद्रस्यैव महत्त्वं वर्तते, अर्थात तिथेः महत्त्वं वर्तते। तिथेः यदा उत्पत्तिः भवति एवं च तिथेर समाप्तिर्यावत् भवति, तयोर्मध्ये यदन्तरं तदेव तिथिमानम् इति, तदेव चान्द्रदिनम् इति अस्माकं शास्त्रेषु प्रतिपादितं वर्तते। एवं च यावत् दिनेश दर्शनं तद्दिनं भवति, परञ्च तद्दिनं किं भवति, अस्मासु जगति एतस्य प्रयोग तावत् सामन पदेन उच्यते, तावत् सामन दिनस्यैव प्रयोगः उदयादुदयं यावत् अस्माभिः कर्तुं शक्यते, क्रियते च। एवमेव सौरदीन पदेन सूर्यस्य एकांश भोगकालः यावत् भवति, कदाचित् मध्यरात्रौ एव उत्पद्यते अपरो अंशस्य यः भागः, एवं च मध्यरात्रौ यावत् तस्य संपूर्तिः भवति, तर्हि तयोर्मध्ये यद् भागं वर्तते, यच्च स्वरूपम् अस्माकं समक्षम् उपस्थितो भवति, तद् दीनपदेन उच्यते। परन्तु सामान्यरूपेण दीनपदस्य यद् प्रयोगम् अस्माकं शास्त्रेषु कृतं वर्तते, तद् वर्तते सावन दिनम् इति। दिनं दिनेशस्य जतुत्र दर्शने तमी तमोहन्तुरदर्शने सति, अर्थात रवेः दर्शने सति तमः भवति, अंधकारस्वरूपम् अर्थात रात्रिः समुपवयति। एवमेव भवति मासेषु विभागः। कुत्रचित् अस्माभिः सौरमासस्य गणना क्रियते, कुत्रचित् चान्द्रमासस्य क्रियते, एवमेव कुत्रचित् सावनमासस्यापि गणना क्रियते। एवं च एकः अधिको मासः अपि समागच्छति। एतादृशः एव अस्मिन्नेवोपक्रमे तावत् क्षयमासोऽपि आगच्छति। मासेषु यद् वैशिष्ट्यं वर्तते, मासलक्षणं यद् प्रकारेण शास्त्रेषु निबद्धं वर्तते, प्रतिपादितं च वर्तते, तत् सर्वं तत्तत् स्थानेषु तत्तत् क्षेत्रविशेषेषु एव संघटते। न केवलं सौरमासस्य प्रयोगः चान्द्रे एव अस्माभिः कर्तुं शक्यते, यतोहि यथा सावन दिन व्यवहारे येन प्रकारेण भेदः प्राप्यते, तावत् अस्माकं शास्त्रे एकस्मिन् सौरमासे कियन्तः दिनानि भवन्ति, एवं च एकस्मिन् सावनमासे कियन्तः दिनानि भवन्ति, एवमेव चान्द्रमासे सावनमासे एतेषां संख्या पृथक् पृथक् वर्तन्ते। क्वचित् 30 सन्ति, कुत्रचित् 31 भवितुम् अर्हन्ति, एवं कुत्रचित् अल्पीयसी एव भवति, 28 एव तुल्यं भवति। एवम् अनयोर्मध्ये यद्वैशिष्ट्यं यच्च स्वरूपम् अस्माकं शास्त्रे प्रतिपादितं वर्तते, वस्तुतः सर्वमपि श्लाघनीयं वर्तते। अस्माकं पूर्वाचार्याः केन प्रकारेण वंशाधारेण भूमौ स्थित्वा खगोलस्य या ग्रहगणना वर्तते, खगोलस्य यद्वैशिष्ट्यं च वर्तते, कालस्य यत् स्वरूपं च वर्तते, तत्सर्वमपि वंशमाध्यमेन, लघुयन्त्रमाध्यमेन, स्वधीयन्त्रमाध्यमेन यथा अस्माकं ग्रन्थेषु निबद्धं, वस्तुतः इदं सर्वमपि स्तोतनीयम् अयं प्रयासः वर्तते, श्लाघनीयो अयं प्रयासः वर्तते अस्माकं समेषामपि कृते। इदानीं भवतां समक्षं यत् स्वरूपं कालस्य वर्तते, यस्य प्रयोगः अस्माकं शास्त्रे कृतं वर्तते, क्रियते च, तत्सर्वमपि चक्रमाध्यमेन आलेखमाध्यमेन च उपस्थापयामि। पश्यन्तु तावत् कीदृशम् अस्य स्वरूपं भवति। मूर्तकालः भवन्तः पश्यन्तु तावत् एकः प्राणः भवति, असु नाम्ना प्राणस्य व्यवहारः अस्माकं शास्त्रे कृतं वर्तते। स तु 10 विपलात्मकम् एव भवति। एवमेव एकं फलं तत्र 6 विपलात्मकं भवति। एवं च यदा 6 फलानि भवन्ति, तावत् एक नाडी घटिका वा अस्माभिः एतस्य आनयनम् अस्माभिः क्रियते। एवं 6 घटिकात्मकेन कालेन एकं नक्षत्रमानम् अहोरात्रं वा उपजायते। यदि 30 अहोरात्राणि भवन्ति अनेन क्रमेण, तदा एकमासस्य सम्पूर्तिः भवति। एवं यदि 12 मासाः भवन्ति, तर्हि एकवर्षमेव।
न केवलं सौरवर्षस्य चान्द्रवर्षस्य नक्षत्रवर्षस्य वक्रत इदम् एतादृशी परिभाषा आचार्यैः दत्ता, अपि तु तत्तत् काले तत्तत् विषय संबंधितेषु सर्वेषाम् अपि यद् मासात्मकं विभागं वर्तते, मासात्मकः यः विभागश्च वर्तते तत्तु 12 मासात्मकम् एव भवितुम् अर्हति। 12 मासात्मके सति एकं वर्षं प्रभवति तावत्, एवं च 30 दिनैः तावत् एकः मासः भवति, न तु अन्या तत्र परिभाषा भवितुं शक्नोति भवति च। एवमेव अमूर्तकालस्य यद् वैशिष्ट्यं वर्तते, अमूर्तकालस्य यत् स्वरूपं च अस्माकं समक्षम् उपस्थितो भवति तद् भवति एकः त्रुटिः यद् भवति तत् भवति सूच्या पद्मपत्रभेदनकालः, अतीव सूक्ष्मतमोऽयं विभागः वर्तते। एवं च षष्टित्रुटयः एकरेणुः तत्र भवति, एवं षष्टिरेणवः ये सन्ति ते एकलवतुल्यः भवति, एवं षष्टिलवः ये सन्ति ते एकलिच्छक्तुल्यम् एव भवन्ति। अनेन प्रकारेण अस्माकं शास्त्रेषु वस्तुतः भवतां समक्षं मया साररूपेण इदं सर्वमपि उपस्थापितं। सन्ति यस्य बहवः भेदाः, बहूनि तादृशानि भेदानि, बहूनि तादृशानि कालमापक यन्त्राणि येषाम् आधारेण अस्माकं शास्त्रे तादृशी गणना आचार्यैः प्रतिपादिता वर्तते। भवतां समक्षं यद् मया उपस्थापितं, यदि समष्टिरूपेण साररूपेण विचार्यते यत् अस्य पाठस्य तावत् के साराः सन्ति, सारांशिका च कीदृशी वर्तते, कथम् एतस्य अध्ययनम् अस्माभिः कर्तव्यम्, अनेन पाठेन कः लाभः तावत् भवतीति कश्च विधिः अङ्गीकर्तव्यः अस्माभिः कालज्ञानस्य, तर्हि यद् निरूपितं वर्तते तत् भवतां समक्षम् उपस्थापयामि। पश्यन्तु तावत् किं भवति यस्य स्वरूपम्। वस्तुतः अस्य जगतः आधारभूतोऽयं कालः ज्योतिषशास्त्रस्य विषयः वर्तते। संस्कृतवाङ्मये कालस्य अतीव विस्तृतरूपेण चर्चा प्रतिपादिता वर्तते, परञ्च यथा भेदोपभेदसहितं विस्तृतं व्याख्यानं कालम् अधिकृत्य ज्योतिषशास्त्रे प्रतिपादितं वर्तते, तथा अन्येषु शास्त्रेषु तथा नोपलभ्यते। अतोस्मादेव कारणात् वक्तुं प्रभवामि यत् वस्तुतः अयं विषयः ज्योतिषशास्त्रस्यैव विषयः वर्तते। एवं च अन्तकृतकालः कलनात्मकः यः भेदः वर्तते, स भेदः वस्तुतः श्लाघनीयः वर्तते। यथा लोके अंतकृतकालस्य प्रयोगः अस्माभिः क्रियते, एवं च कलनात्मककालस्य, तथैव ज्योतिषशास्त्रेऽपि प्रतिपादितं वर्तते। एवं च कलनात्मके काले ये नवविधकालमानानि सन्ति तान्यपि विशेषेण अस्माकं कृते गृहीतव्यानि सन्ति, येषाम् आधारेण जगतः गणना, समग्रस्यापि विश्वस्य गणना, भूगोलस्य खगोलस्य वा गणना अस्माभिः सारल्येन कर्तुं शक्यते। एवं च ये अमूर्तकालः सन्ति, यः च अमूर्तकालः वर्तते, सूक्ष्मकालः वर्तते, तेन आधारेण गणना अस्माभिः न कर्तुं शक्यते। अतः ज्योतिषशास्त्रे स्थूलकालस्यैव गणना अस्माकं शास्त्रे कृता वर्तते।